मान्याः यतन सभायाः अध्यक्षाः आचार्याः गणेश ईश्वर भट्टमहोदयः एवं अन्ये च पत्रप्रस्तोतारः परिसरस्य अस्य निदेशकाः आचार्याः हंसधर झा महोदयाः अन्ये च सभायाम् उपस्थिताः विद्वांसः परिसरस्य प्राणभूताः छात्राः अद्य चिन्तनम् इति विषयम् अधिकृत्य किञ्चित् अत्र विषयम् उपस्थापयितुम् इच्छामि। किमर्थं चिन्तनम् इत्येव मया विषयः स्वीकृतः इति पृष्टे अनेके अस्माकं छात्राः भूतपूर्वछात्राः सम्प्रति अधीयानाः छात्राः समस्याः सन्ति। कथं समस्यायाः परिहारोपायः कर्तुं शक्यते। अनेके छात्राः चिन्तामग्नाः दृश्यन्ते, चिन्तया पीडिताः सन्ति, त्रस्ताः सन्ति। यथा नित्यम् अस्माभिः अल्पाहारः भोजनम् इत्यादिकं क्रियते, तथा चिंता अस्माकं जीवने नित्यं प्रवर्तते। एषा स्थितिः अस्माकम् अस्ति। किं चिंता एव अस्माभिः कर्तव्या उत चिन्तायाः परिहारोपायः अस्ति इति पृष्टे अवश्यम् अस्ति। चिंता अस्माभिः कदापि नैव करणीया। यतोहि चिंता अस्माकं आरोग्यं नाशयति, अस्वास्थ्यं जनयति। चिंता अस्माभिः चिंता कदापि न कर्तव्या, अपि तु चिन्तनम् अस्माभिः कर्तव्यम्। काचित् समस्या अस्ति इति चिन्तयामः, समस्यायाः परिहारोपायः अपि अस्ति। पन्थाह्वानम् अस्माकं सम्मुखे अस्ति इत्युक्तौ पन्थाह्वानस्य परिहारोपायः अपि अस्ति। अथवा अस्माभिः ताः समस्याः दूरीकर्तुं शक्यन्ते, अतः ताः समस्याः अस्माकं समक्षे समागताः सन्ति इत्यादिकम् अस्माभिः चिन्तयितुं शक्यन्ते। अतः चिन्तनम् इति विषयः मया अद्य प्रस्तोतुम् इष्टः विषयः वर्तते। चिन्तनं कुत्र प्रवर्तते? चिन्तनस्य स्थानं किम्? वस्तुतः चिन्तनम् इत्येषः विषयः मनोवैज्ञानिकः विषयः अस्ति, किन्तु मनोविज्ञानिनः एव मनः अस्तित्वम् आदौ तिरस्कुर्वन्ति। आत्मनः विज्ञानं मनोविज्ञानं, मस्तिष्कस्य विज्ञानं मनोविज्ञानं, मनसः विज्ञानं मनोविज्ञानम्। एतत् सर्वं परित्यज्य किमर्थं परित्यागः इत्युक्तौ किमपि स्पष्टं रूपं नास्ति, दृग्गोचरं किमपि रूपं नास्ति। अतः एतत् सर्वं वयं त्यजामः, व्यवहारस्य विज्ञानं मनोविज्ञानम् इति स्वीकुर्मः इति वदन्ति। अद्यत्वे तु काग्निटिव् सैकालजि इत्युच्यते, संज्ञानात्मकं मनोविज्ञानम् इति अद्यत्वे प्रवर्तते। मनोविज्ञानस्य इत्थं रूपम् अस्माभिः स्वीक्रियते। किन्तु वयं भारतीय मनोविज्ञानं पश्यामः, तत्र मनसः अस्तित्वं स्पष्टतया उक्तमस्ति। सुखाद्युपलब्धि साधनम् इन्द्रियं मनः इत्युच्यते। यत् सुखं जायते, यद्वा दुःखं जायते, तस्य कारणीभूतम् अस्ति मनः इति। तर्हि मनसः उत्पत्तिः कथं भवति इत्युक्तौ उपनिषत् प्रमाणम्। चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत इत्युच्यते। चन्द्रमसा मनसः उत्पत्तिः अस्ति। अतः अस्माभिः मनसः अस्तित्वं स्वीकर्तव्यम्। मनोविज्ञानिनः अपि वाचा साक्षात् मनसः अस्तित्वं न स्वीकृतवन्तः, किन्तु मनसः अस्तित्वं विविधेषु विचारेषु दर्शितवन्तः। किमर्थम् इत्युक्तौ चिन्तनं मनसः प्रक्रिया इति वुड्वर्थ इत्याख्यः वदति। चिन्तनं मानसिकम् अस्ति, समस्यायाः समाधानात्मक अन्वेषणं ज्ञातुं शक्यते इति अयं वदति। चिन्तनं मानसिकक्रिया अस्ति।
मानसिक क्रियया एव अस्माभिः चिन्तापि कर्तुं शक्यते, चिन्तनमपि कर्तुं शक्यते। अतः एव उक्तवान् अहं चिन्तायाः परिहारोपायः किमपि अस्ति चेत् चिन्तनमेव अस्ति इति। अस्माकं मनसि एव चिन्तनं प्रवर्तते। तर्हि मनसः का प्रक्रिया चिन्तनसन्दर्भे इति पृष्टे प्रत्यक्षीकरणम् आदौ अस्माभिः धारणा कर्तव्या भवति। अस्माकं समक्षे यः कोऽपि विचारः भवति अथवा काचित् समस्या भवति अथवा किमपि चित्रं भवति, तद्विषये अस्माभिः चिन्तनं कर्तव्यं। तर्हि आदौ धारणा अस्माभिः कर्तव्या भविष्यति। तस्य प्रत्यक्षीकरणम् अस्माभिः कर्तव्यं। मनोविज्ञानेन वदन्ति पर्सिप्शन् इति वदन्ति। एवमेव द्वितीयः अंशः भवति अवधानं। मनसः प्रक्रियायाम् अवधानम् अन्तर्भवति। अस्माभिः आदौ निरीक्षणं कर्तव्यं, ध्यानम् अत्र स्थापनीयं, ध्यानस्य केन्द्रीकरणम् आवश्यकं भवति। ततः परं भवति स्मरणम्। अस्माभिः अस्माकम् अनुभवः चिन्तायाः दूरीकरणार्थम् उपयोक्तव्यं भवति। अस्माकम् अनुभवाः उपयोक्तव्याः भवन्ति। अस्माकं स्मृतिपटले तादृश अनुभवाः भवन्ति। संस्कारमात्रजन्यं ज्ञानं स्मृतिः इत्युच्यते। संस्कारेण स्मृतिः भवति, स्मरणं भवति। अतः तादृश्यः स्मृतयः अस्माभिः चिन्तनीयाः, तादृशी स्मृतिः अपेक्षते। अग्रे भवति भाषा अपेक्षते। यदि भाषा एव नास्ति तर्हि मनः कथं चिन्तयति? अतः भाषा चिन्तनार्थम् आवश्यकी भवति। भाषा या कापि भवतु, माइंड इट्स मैस्ट्रेस इति ग्रन्थे स्वामी शिवानन्दवर्याः वदन्ति, भाषा या कापि भवितुम् अर्हति चिन्तनार्थम्, इयमेव भाषा आवश्यकी इति नास्ति, किन्तु भाषा भवितुम् अर्हति। संस्कृत भाषायाम् अस्माभिः चिन्तनं क्रियते चेत् तदेव चिन्तनम् आङ्ग्लभाषया अपि कर्तुं शक्यते, तदेव हिंदी भाषया अपि कर्तुं शक्यते, अस्माकं मातृभाषया अपि तदेव चिन्तनं विधातुं शक्यते इति स्वामी शिवानन्दवर्याणां वचनम् अस्ति, अभिप्रायः अस्ति। रामः वनं गच्छति इति अस्माभिः उच्यते चेत् राम गोस् टु फारेस्ट् इति अस्माभिः आङ्ग्लभाषया अपि वक्तुं शक्यते। अतः चिन्तनार्थं भाषा अपि अपेक्षते। यदि मनः भाषामपि जानाति तर्हि तया भाषया अस्माभिः चिन्तनं कर्तुं शक्यते। अतः वुड्वर्थ महोदयेन समस्यायाः समाधानम् अथवा मानसिकी प्रक्रिया इति यत् लक्षणम् अभिहितम्, इदं लक्षणम् अस्माभिः एवं चतुर्षु अंशेषु स्वीकर्तुं शक्यते। एवमेव चिन्तनं किमपि उद्देश्यम् आश्रित्य भवति। किमपि उद्देश्यमेव नास्ति तर्हि चिन्तनं प्रवर्तते वा? चिन्तनं न प्रवर्तते। किमपि अस्माकं लक्ष्यं स्यात्, कश्चन विषयः भवेत्, विषयः यदि नास्ति चिन्तनं शक्यते वा? चिन्तनं न शक्यते। अस्माकं लक्ष्यं निश्चितं स्यात्। चिन्तनम् इति अहं विषयं स्वीकृतवान्, अतः चिन्तनविषये चिन्तनम् आरब्धवान्। यदि पाठनार्थं कक्षायाम् अन्यं कमपि विषयं स्वीकरिष्यामि, किमपि विषयं स्वीकरिष्यामि, तद्विषये चिन्तनम् आरम्भं करिष्यामि। यदि उद्देश्यं नास्ति तर्हि अस्माकं चिन्तनमपि न प्रवर्तते, मनः अपि निष्क्रियः भविष्यति। अतः चिन्तनार्थम् अस्माकं कृते एतद् आवश्यकमस्ति। किमपि उद्देश्यम् अस्माभिः सर्वदा लक्ष्यीकर्तव्यमस्ति। अतः चिन्तनम् उद्देश्यं लक्ष्यीकृत्य प्रवर्तमानप्रक्रिया इति अस्माभिः वक्तुं शक्यते। एवं व्यवहारेण चिन्तनं स्मरणप्रक्रिया अपि अस्ति। किमपि वयम् अधिगच्छामः, केचन वदन्ति, मम अध्ययनकालादहं श्रुतवान्, शिक्षाशास्त्रं तु सर्वेषां शास्त्राणाम् अपकाराः भवन्ति।
शिक्षाशास्त्रं कथम् अपकारकं शास्त्रं भवति इत्युक्तौ तत्रापि एतैः साधनम् उपस्थाप्यते। यतोहि शिक्षाशास्त्रस्य अध्ययनं क्रियते चेत् पूर्वम् अधीतस्य शास्त्रस्य, मया अधीतं न्यायशास्त्रं, पुनः यदा शिक्षाशास्त्रम् अध्येतुम् आगतवान् तदानीम् अहं यदि न्यायशास्त्रस्य विस्मरणं करिष्यामि तर्हि शिक्षाशास्त्रं तत्र हेतुः भवति इति वदन्ति। तर्हि कथम् इदम् अस्माभिः अङ्गीकर्तुं शक्यते? वस्तुतः वैयक्तिकः मम दोषः अस्ति। यदि अहं न्यायशास्त्रं विस्मरामि तत्र मम कारणमस्ति, अनभ्यासः कारणमस्ति। अनभ्यासे विषं विद्या इत्युच्यते। अतः स्मरणेन अस्माभिः चिन्तनं कर्तुं शक्यते। अतः चिन्तनं स्मरणात्मिका काचित् प्रक्रिया भवति। यदि स्मरणं नास्ति विषयस्य विस्मरणम् अवश्यं भविष्यति। अतः चिन्तनम् अस्माभिः कर्तव्यम्। अधीतस्य विषयस्य स्मरणं सप्ताहे, मासे, वर्षे एकवारं वा अस्माभिः अवश्यं कर्तव्यम्। विषयः यः कोऽपि भवतु, तस्य स्मरणं क्रियते चेत् पुनः तस्य जागृतिः भवति, जागृतावस्थायां भवति। अन्यथा अचेतनावस्थां प्रविशति अस्माकम् अथवा अस्माभिः अधीताः विचाराः। अतः अस्माभिः स्मरणं कर्तव्यम्। अतः चिन्तनं स्मरणात्मिका काचित् प्रक्रिया अस्ति इति वक्तुं शक्यते। एतावदेव नास्ति, अस्माभिः नूतनज्ञानमपि प्राप्यते। केवलं पुस्तके विद्यमानाः विचाराः एव किम् अस्माभिः प्राप्यन्ते? न, अस्माभिः नूतनविषयाः अपि सम्प्राप्यन्ते। अतः अस्माभिः वक्तुं शक्यते चिन्तनं नूतनज्ञानप्राप्तौ कारणम् अस्ति इति। पूर्वतनज्ञानेन वयं नूतनं ज्ञानम् अर्जयामः, नूतनं किञ्चित् वयम् अधिगच्छामः। यः कोऽपि विषयः अस्माभिः अधिगम्यते तर्हि आदौ पूर्वज्ञानं तत्र अन्विष्यते अध्यापकैः। कः विषयः छात्राणां पूर्वज्ञानत्वेन तिष्ठति इति। अतः पूर्वज्ञानम् आवश्यकं, ततः परं नूतनज्ञानम् अपि वयं प्राप्तुं शक्नुमः। अनेके विचाराः नूतनाः सन्ति। अद्यत्वे सैकालजि इति वयं वदामः, टेक्नालजि इति वदामः। एतत् कथं जातम्? आदौ अस्माकं सर्वत्र भूमौ एव पश्यामः लैण्ड्लैन् आसीत्। अद्यत्वे वयं पश्यामः स्मार्ट् फोन् अस्ति। एतत् कथं जातं? नूतनस्य वस्तुविशेषस्य आविष्कारः दृश्यते। एतत् नूतनविषयस्य चिन्तनेन ज्ञातमस्ति। पूर्वज्ञान आधारेण नूतनस्य विषयस्य स्मरणं कृतम्। अतः चिन्तनम् इत्युक्तौ नूतनज्ञानप्राप्तौ कारणीभूतं वर्तते। एवं चिन्तनं समस्यायाः परिहारोपायार्थमपि उपयुज्यते, स्मरणार्थमपि चिन्तनम् अपेक्षते। इत्थं चिन्तनं मनसः उत्कृष्टः विचारः भवति। चिन्तनं मानसिकव्यापारः भवति। उत्कृष्टः मानसिकव्यापारः भवति चिन्तनम् इति वक्तुं शक्नुमः। चिन्तनं नास्ति चेत् अस्माकं शक्तिरपि नास्ति। चिन्तनं मनुष्याणां शक्तिः अस्ति। वयम् इतरप्राणिभ्यः पृथग्भूताः सन्ति स्मः अथवा श्रेष्ठाः स्मः इत्युक्तौ तत्र कारणीभूतं भवति चिन्तनमपि। आहारनिद्रादिकम् एवं स्मृतिग्रन्थेषु उक्तमस्ति। एतद् विहाय वयं लोके पश्यामः, केवलम् अस्माकम् आहारनिद्रादि मात्रं नास्ति इत्युक्तौ अस्माकं चिन्तनं तत्र कारणीभूतमस्ति। इतोपि अतिरिक्तं धर्मस्य आचरणम् अस्माभिः कर्तव्यं। धर्मो हि तेषाम् इति को विशेषः। धर्मस्य आचरणेन वयं पृथग्भूताः श्रेष्ठाः भवितुं शक्नुमः इति विचारः। अतः चिन्तनम् अस्माभिः वक्तुं शक्यते मनसः व्यापारः अस्ति। इत्थं मनसः व्यापारः भवितुम् अर्हति यथा धर्मस्य विषये अस्माभिः चिन्तनं कर्तुं शक्यते। अतः चिन्तनस्य एवं स्वरूपं वयं द्रष्टुं शक्नुमः। एतादृशस्य चिन्तनस्य चत्वारः प्रकाराः मुख्यतया सन्ति। तत्र प्रथमः प्रकारः भवति समीक्षात्मकं चिन्तनं, द्वितीयः प्रकारः भवति रचनात्मकं चिन्तनं, तृतीयः प्रकारः भवति तार्किकं चिन्तनं, चतुर्थः प्रकारः भवति विश्लेषणात्मकं चिन्तनम्। इत्येवम् अस्माभिः चत्वारः प्रकाराः अस्माभिः मुख्यतया तत्र चिन्तनसन्दर्भे द्रष्टुं शक्यन्ते।
तत्र प्रथमः प्रकारः भवति समीक्षात्मकः प्रकारः। समीक्षात्मकं चिन्तनम् इति वदामः। किं समीक्षात्मकं चिन्तनं? समीक्षात्मकं चिन्तनम् एकः मार्गः अस्ति। अस्माभिः विषयम् अधिकृत्य चिन्तनं कर्तव्यम् इत्युक्तौ अस्माभिः विश्लेषणात्मकं चिन्तनं कर्तव्यम्। अतः समीक्षात्मकं चिन्तनम् आवश्यकं भवति। अस्माकं ये केऽपि विचाराः सन्ति तेषां विचाराणां मूल्याङ्कनम् अस्माभिः विधेयं। कः विषयः अस्ति, कथम् अस्माभिः चिन्तनं कर्तव्यम् इति विषये अस्माभिः समीक्षा कर्तव्या भवति। अन्यथा अन्तर्मुखिनः स्याम वयं। विश्लेषणं यदि कुर्मः तर्हि बहिर्मुखिनः स्याम। युङ् महोदय वदति व्यक्तित्वं द्विविधं भवति, इंट्रोवर्ट् एक्स्ट्रोवर्ट्, अंतर्मुखी बहिर्मुखी इति वदति। एतदेव कारणमस्ति। यः समीक्षात्मकं चिन्तनं करोति सः बहिर्मुखी व्यक्तिः भवति। समीक्षात्मकं चिन्तनम् आवश्यकमस्ति। विशिष्य समीक्षात्मकं चिन्तनं वादविवादादिषु अपेक्षते। वादः अस्ति, विद्यालयेषु चरवाण्याः उपयोगः कर्तव्यः उत न इति वादस्य विषयः अस्ति। अत्र अंशद्वयम् अन्तर्भवति। विद्यालयेषु चरवाण्याः उपयोगः आवश्यकः। किमर्थम् इत्युक्तौ चरवाणी एव अद्यत्वे अपेक्षते। अन्यथा अस्माभिः पुस्तकानि आनेतव्यानि भवन्ति। अन्तर्जालाधिगमः अपि अद्यत्वे प्रवर्तते। कंप्यूटर बेस्ड अधिगमः, संगणकाधारित अधिगमः अद्यत्वे प्रवर्तते। अतः एतत् अपेक्षते। मोबाइल माध्यमेन एव वयं सर्वाणि कार्याणि साधयितुं शक्नुमः। अध्ययनमपि अत्रैव सम्भवति। कश्चन विचारः अस्ति। अपरः विचारः भवति मोबाइल उपयोगः नैव कर्तव्यः। किमर्थं मोबाइल उपयोगः न कर्तव्यः, चरवाण्याः उपयोगः विद्यालयेषु नैव कर्तव्यः इति पृष्टे छात्राः मोबाइल एव पश्यन्ति, पुस्तकं न पश्यन्ति, अध्ययनं न करिष्यन्ति। किमपि वयं पृच्छामः, सर् अहम् एतत् सम्बद्धमेव विषयम् अन्विषन् आसम्, पश्यन्तु मोबाइल पश्यन्तु इति छात्राः वदन्ति। किन्तु कदाचित् वाट्सप् वा, कदाचित् फेस्बुक् वा, कदाचित् यूट्यूब् वा एवं दृश्यमानोऽपि छात्रः इत्थं तत्र समाधानं वक्ष्यति। अतः समीक्षात्मकं चिन्तनं वादविवादादिषु अपेक्षते। मोबाइल उपयोगः अस्माभिः यत्पर्यन्तं तस्य सीमा का स्यात्, व्याप्तिः का स्यात् इति अस्माभिः निश्चेतव्यम्। अध्ययनार्थं मोबाइल उपयोगः, चरवाण्याः उपयोगः समीचीनः एव भवति। अतः तावन्मात्रम् अस्माभिः चरवाण्याः उपयोगः कर्तव्यः। ततः परम् अन्यविषयेषु चरवाण्याः उपयोगः अध्ययनसमये वा परित्यक्तव्यः। मोबाइल दुरुपयोगः अपि अस्ति। अस्माकं शरीरस्योपरि हानिं जनयति। यदि वयं 10 एकादशवादनपर्यन्तं चरवाणीं पश्यामः, निद्रां कर्तुं गच्छामः तर्हि निद्रा एव घण्टाद्वयं यावत् न याति। एषा स्थितिः भवति। अतः मोबाइल दुरुपयोगः अपि अस्ति, सदुपयोगः अस्ति। सदुपयोगार्थं मोबाइल उपयोगः कर्तव्यः, दुरुपयोगार्थं मोबाइल उपयोगः नैव कर्तव्यः इति निष्कर्षः अस्माभिः प्राप्तव्यः। इत्युक्तौ समीक्षात्मकं चिन्तनम् अस्माकं कृते आवश्यकं भवति। एवमेव चिन्तनस्य द्वितीयः प्रकारः अस्ति रचनात्मकः प्रकारः। रचनात्मकं चिन्तनं कथं भवति? चिन्तनं सपदि सम्पूर्णं चिन्तनम् एकवारं भवति वा? न भवति। यथा भित्तिनिर्माणम् अस्माभिः इष्टिकया क्रियते, इष्टिकाः योजयित्वा भित्तिनिर्माणं कुर्मः, तथा एव चिन्तनमपि भवति। रचनात्मकं भवति, निर्माणात्मकं भवति चिन्तनं। यं कमपि वयं विषयम् अधिकृत्य चिन्तनम् आरम्भं कुर्मः तर्हि तद्विषये तत्र परिष्कारः अस्माभिः प्राप्तव्यः। इदमित्थम् इति अस्माभिः सिद्धान्तः प्राप्तव्यः। तर्हि अस्माभिः रचनात्मकमार्गः चिन्तने अनुसर्तव्यः भवति। अतः एतादृशचिन्तनम् अस्माकं कृते आवश्यकम्।
पूर्वज्ञानं नूतनज्ञानं यतो हि नूतनज्ञानप्राप्तौ चिन्तनं कारणीभूतं भवति इति अहं पूर्वम् उक्तवान्। अतः रचनात्मक प्रक्रिया भवति चिन्तनं। कथं रचना इत्युक्तौ अद्यत्वे वयं पश्यामः विज्ञानक्षेत्रे एतत् स्पष्टं भवति, रचनात्मकता स्पष्टतया दृश्यते। अद्यत्वे वयं चन्द्रग्रहं प्रति गतवन्तः, यतोहि तत्र पराजयोऽपि आसीत्, विजयोऽपि अन्ते प्राप्तः अस्ति। अतः अस्माभिः तत्र यशः प्राप्तौ कारणं किं, तत्र का स्थितिः वर्तते, यतोहि अस्माकं साक्षात् तत्र प्रत्यक्षसम्बन्धो नास्ति, प्रत्यक्षसन्निकर्षः अत्र नास्ति। तर्हि कथम् अस्माभिः तत्र चन्द्रग्रहस्य अन्वेषणं कृतं, चन्द्रग्रहस्य स्वरूपम् अस्माभिः अवगतम् इत्युक्तौ तत्र रचनात्मकं चिन्तनम् अस्माभिः तत्र अस्माभिः इत्युक्तौ वैज्ञानिकैः भारतदेशीय विज्ञानिभिः कृतं। तथा कृत्वा विज्ञानिनः चन्द्रग्रहं प्रति प्राप्तवन्तः। अद्यत्वे सर्वत्रापि ग्रहस्योपरि गन्तुं विज्ञानिनः यतमानाः दृश्यन्ते। रचनात्मकं चिन्तनम् अपि आवश्यकम्, अनुसन्धातॄणामपि रचनात्मकं चिन्तनम् अपेक्षते। वयं तु शिक्षाक्षेत्रे भवामः, अहम् अध्यापकः अस्मि, मम सम्मुखे कक्षायां भवन्ति छात्राः, तेषामपि रचनात्मकचिन्तनम् अपेक्षितं वर्तते। यतोहि विषयाणां ग्रहणं कर्तव्यम्, अनुसन्धातॄणां छात्राणां च इदं चिन्तनम् आवश्यकं भवति, रचनात्मकं चिन्तनं। तृतीयं भवति तार्किकं चिन्तनं, लाजिकल् थिङ्किङ्ग् इति वदामः। शास्त्रे उच्यते ऊहस्तर्कः, अविज्ञाततत्त्वे अर्थे कारणोपपत्तितः तत्त्वज्ञानार्थम् ऊहस्तर्कः इति गौतमसूत्रम् अस्ति। कदा तर्कः क्रियते, यदा अस्माकं साक्षात् सम्बन्धः नास्ति तदानीं वयं तर्कणं कुर्मः। अस्माकं शरीरे एव अनेके विशिष्टाः अंशाः ज्ञातव्याः सन्ति, किन्तु तत्र प्रत्यक्षसम्बन्धो नास्ति अस्माकं, तत्र अस्माभिः तर्कणमेव क्रियते, अनुमानमेव क्रियते अस्माभिः। जठरस्य स्वरूपं किं स्यात्, हृदयस्य स्वरूपं किं स्यात्, मस्तिष्कस्य स्वरूपं किं स्यात्, एवं वयं चिन्तयामः। अतः एतादृशं सर्वम् अस्माभिः चिन्तनं कर्तव्यम् इत्युक्तौ तार्किकं चिन्तनम् एव कर्तव्यं भवति। यदि धूमः दृश्यते तर्हि अस्माभिः वक्तुं शक्यते पर्वतो वह्निमान् धूमात् इति। कथं, यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति अस्माकं चिन्तनम्। अतः तार्किकं चिन्तनम् अपि आवश्यकं भवति। इदं चिन्तनस्य तृतीयप्रकारत्वेन अस्माभिः स्वीकर्तुं शक्यते। एतादृशं चिन्तनं विशिष्य क्रीडादिषु अपि वयं पश्यामः। नायकाः ये भवन्ति ते तार्किकं चिन्तनमेव करिष्यन्ति। अद्य अस्मिन् क्रीडाङ्गणे क्रिकेट् क्रीडा भविष्यति इत्युक्तौ तत्र टार्गेट् किं स्यात् इति नायकः निश्चिनोति। यदि टास् जेष्यति तर्हि आदौ बैटिंग कर्तव्यम् उत बॉलिंग कर्तव्यं, फील्डिंग कर्तव्यम् इति निश्चिनोति। तार्किकं चिन्तनं कारणमस्ति। अतः तार्किकं चिन्तनं नायकानाम् अपि भविष्यति, आवश्यकता भविष्यति। एवमेव चिन्तनस्य चतुर्थः प्रकारः अस्ति, विश्लेषणात्मकं चिन्तनम् अस्ति। विश्लेषणात्मकं चिन्तनम् इत्युक्तौ विचारस्य व्याप्तिः नास्ति। यथा समुद्रस्य व्याप्तिः अस्माभिः निश्चेतुं न शक्यते, तथा एव विचाराणामपि अस्ति। विषयस्तु महान्, समयस्तु अल्पः इति वदामः। अतः विषयाणां भागः खण्डशः अस्माभिः कर्तव्यः अस्ति। अध्यापकैः अस्माभिः एकस्मिन् दिने एव एकः ग्रन्थः पाठयितुं शक्यते वा? न शक्यते। तत्र पृथक् पृथक् विभागं कृत्वा अस्माभिः पाठनीयं भवति। पञ्चलक्षणी इति ग्रन्थः अस्ति, एकस्मिन् दिने एकस्य लक्षणस्यापि पूर्णतया पाठनं कर्तुं न शक्यते। केवलं साध्याभावदवृत्तिव्याप्तिः इति वयम् एकस्यां कक्षायां वक्तुं शक्नुमः। तत्र परिष्काराः सन्ति।
अन्ते सामानाधिकरण्य व्याप्तिः इति सिद्धान्त लक्षणत्वेन अस्माभिः पाठनीयं भवति। आवर्षम् अस्माभिः पाठनीयं भविष्यति। केवलं तत्र पञ्चलक्षणानाम् एव पाठनम् अस्माभिः कर्तुं शक्यते। व्याप्तिपञ्चकम् इति विश्लेषणम् एव तत्र आवश्यकं भवति। विश्लेषणं न कुर्मः छात्राणाम् अवबोधः न जायते। साध्याभाववदवृत्तित्वं व्याप्तिः इति एकं लक्षणमस्ति। तत्र पृथक् पृथक् साध्यं, साध्याभावः, साध्याभावद् अवृत्तिः, साध्याभावद्वृत्तिः, एवं रीत्या यदा पदच्छेदः पदविभागः कृत्वा पाठ्यते तदानीमेव छात्राः अवगच्छन्ति। पुनः तत्र लक्षणे समन्वयः अस्माभिः दर्शनीयः भवति। सद्धेतौ कथं समन्वयः भवति, असद्धेतौ कथं समन्वयः न भवति इति अस्माभिः पाठनीयं। अतः विश्लेषणात्मकं चिन्तनं शिक्षकाणां कृते अपेक्षते। विश्लेषणम् अस्माभिः कर्तव्यमेव भवति। कदाचित् एतदेव आगमनात्मकं चिन्तनं निगमनात्मकं चिन्तनम् इत्यपि उच्यते। संश्लेषणात्मकं चिन्तनं विश्लेषणात्मकं चिन्तनम् इत्यपि अस्माभिः अत्र कर्तुं शक्यते। तदा अस्माभिः संक्षेपेण विद्यमानं विस्तरेण प्रस्तोतव्यं, विस्तरेण विद्यमानं संक्षेपेण अस्माभिः प्रस्तोतव्यम् इति अस्माभिः ज्ञातव्यम्। अन्यः अपि प्रकारः अत्र अस्माभिः दर्शयितुं शक्यते। सः प्रकारः भवति समस्या समाधानात्मकं चिन्तनं। पञ्चमः प्रकारः अपि अस्माभिः कर्तुं शक्यते। समस्यायाः समाधानं मनोविज्ञाने अन्तर्दृष्ट्यधिगमः इति कश्चन अधिगमः अस्ति। अधिगमस्य प्रकारः अस्ति। अधिगमसिद्धान्तस्य कश्चन प्रकारः अस्ति। तत्र चिम्पाञ्जीं स्वीकृत्य मनोविज्ञानिनः प्रयोगं कृतवन्तः। पेटिकायां स्थापितवन्तः चिम्पाञ्जी इत्याख्यं। तदा तत्र उपरि कदलीफलानि स्थापितानि। कथं कदलीफलं प्राप्तव्यं तत्र समस्या आसीत्। बुभुक्षा अस्ति, बुभुक्षायाः परिहारार्थं कदलीफलं प्राप्तव्यं। कथं सम्भवति? श्रान्तिः अस्ति। तदानीमपि तदा एकत्र उपविशति। तदानीं बुद्धो आयात् कथं प्राप्तव्यं। तत्र इष्टिकाः सन्ति, इष्टिकाः स्थापनीयाः। तदानीमपि न प्राप्यते। तर्हि कथं? तत्रैव दण्डः दृश्यते। दण्डः मया स्वीकरणीयः, एवम् इष्टिकायाः उपरि मया स्थातव्यम्, एवं दण्डेन मया प्राप्तुं शक्यते फलानि इति चिन्तनं जातम्। एवं चिन्तनं समस्या समाधानात्मकं चिन्तनम्। एवमेव एल् थर्नडैक् महोदयः अपि प्रयत्न पराजय सिद्धान्तः इति अधिगमस्य सिद्धान्तं प्रतिपादयति। यत्नदोषसिद्धान्तः, ट्रयल् एण्ड् एरर् मेथड्। तत्रापि बुभुक्षा आसीत् मार्जालस्य। कथं बहिरागन्तव्यं पेटिकातः? एवम् अस्माभिः समस्या समाधानार्थमपि चिन्तनं कर्तुं शक्यते। चिन्तनं समस्यायाः समाधानात्मकरूपेण अपि अस्माभिः स्वीकर्तुं शक्यते। स्वामी शिवानन्दपादैः चिन्तनस्य प्रकारद्वयम् उक्तम्। ये प्रकाराः एतावत्पर्यन्तं मया प्रतिपादिताः, तत्र सर्वत्रापि प्रकारद्वयम् अस्माभिः अन्वेतुं शक्यते। मनोविज्ञानेपि एषः प्रकारः अस्ति। तैः उक्तः प्रकारः एवं वर्तते। चिन्तनस्य उत्तमचिन्तनं दुष्टचिन्तनम् इति तैः शब्दः प्रयुक्तः। तदेव मनोविज्ञाने सकारात्मकं चिन्तनं नकारात्मकं चिन्तनं, पासिटिव् थिङ्ग्स् एण्ड् नेगेटिव् थिङ्ग्स् इत्युच्यते। सकारात्मकं चिन्तनम् अस्माभिः कर्तव्यं। पासिटिव् चिन्तनम् आवश्यकम्। अस्माकं यदि विकासः आवश्यकः, ज्ञानम् आवश्यकं, तर्हि अस्माभिः सकारात्मकं चिन्तनं कर्तव्यं। समस्या परिहारोपायः कथं? नेगेटिव् अस्ति चेत्, नकारात्मकचिन्तनम् अस्ति चेत् न शक्यते। सकारात्मकचिन्तनेन समस्यायाः परिहारोपायः शक्यते। स्मरणं कर्तव्यं, तर्हि स्मरणं मर्तुमहं शक्नोमि, धारणां कर्तुं शक्नोमि इति सकारात्मकचिन्तनं स्यात् अस्माकं। तदानीमेव शक्यते, अन्यथा स्मर्तुमपि न शक्यते। एषा स्थितिः भवति। अतः सकारात्मकं चिन्तनम् इति। एवमेव दुष्टं चिन्तनं भवति। अहम् अधिगन्तुं न शक्नोमि, अहं परीक्षायाम् उत्तीर्णः भवितुं न शक्नोमि, एवं यदि चिन्तयति कश्चित्, तर्हि नकारात्मकं चिन्तनं भविष्यति। अस्माभिः अस्माकं सामर्थ्यम् आदौ चिन्तनीयम्।
नकारात्मक चिन्तनस्य निवारणार्थम् अस्माभिः कर्तुं शक्यते। एवं सकारात्मकं चिन्तनं नकारात्मकं चिन्तनम् इत्यपि अस्माभिः प्रकारद्वयं यथा शिवानन्दवर्यैः स्वामिपादैः उक्तं तदेव मनोविज्ञानेपि सकारात्मकं चिन्तनं नकारात्मकं चिन्तनम् इति प्रतिपादितं वर्तते। एवं वयं यदा चिन्तनं कुर्मः अत्र यदा वयं चिन्तनं कुर्मः चिन्तयामः तदा अनेके अवरोधाः भवन्ति। के अवरोधाः इत्युक्तौ पूर्वाग्रहः। यः कोऽपि विषयः अस्माभिः अधिगम्यते तदानीम् अस्माकं काचित् धारणा भवति एषः विचारः एवं स्यात् इति। तथा एव यदि विषयः न भवति तदानीम् अहम् एतत् शास्त्रं नाधिगच्छामि, अहं शास्त्रं परित्यज्य अन्यत् शास्त्रम् अध्येतुं गच्छामि, एतस्य विषयस्य चिन्तनम् अहं कर्तुमेव न शक्नोमि। पूर्वकल्पिताः धारणाः अस्माकं भवन्ति। पूर्वकल्पितधारणारूपेण यदा स्थितिः न भवति, परिस्थितिः न भवति, तदानीम् अस्माकं चिन्तनम् अवरुद्धं भविष्यति। यथा किमपि पुस्तकं वयं पठितुम् उपविशामः, एकं वा पुटद्वयं वा पठित्वा कदाचित् स्थगयामः, कालान्तरे तत् पुस्तकं पार्श्वे स्थापयामः, किं भविष्यति? एवं पुटद्वयं पठित्वा अग्रे किमपि नास्ति। मनुस्मृतिविषयेपि कदाचित् श्रूयते, पङ्क्तिद्वयं श्रुत्वा न स्त्री स्वातन्त्र्यमर्हति इति श्रुत्वा मनुस्मृतेः दहनमपि केचन कृतवन्तः इति। किमर्थं? पूर्वाग्रहः आसीत्। तत्र स्त्रीणां सशक्तीकरणार्थमपि यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इति तावत्पर्यन्तम् अध्ययनमेव न कृतवन्तः मनुस्मृतिग्रन्थस्य। पूर्वाग्रहः अपि चिन्तनस्य अवरोधकत्वेन अस्माभिः कर्तुं शक्यते। एवमेव संवेगः अपि अवरोधकः भवति। संवेगाः स्वभावतः भवन्ति। दुःखं, सुखं, क्रोधः एवं संवेगाः भवन्ति। यदा संवेगाः भवन्ति तदानीम् अस्माभिः चिन्तनं कर्तुं न शक्यते। यदा संवेगाः न भवन्ति तदानीम् अस्माभिः चिन्तनं कर्तुं शक्यते। संवेगाः निर्णयस्य चिन्तनस्य प्रतिकूलाः भवन्ति। संवेगरहितपरिस्थितिः, शान्तं वातावरणं, यदा चित्तं शान्तं भवति तदानीं चिन्तनं कर्तुं शक्यते। अतः संवेगाः अपि अवरोधं जनयन्ति। एवं सूचनायाः अभावः, कदाचित् अस्माभिः अस्पष्टा सूचना प्राप्यते, तदा एव चिन्तनम् आरभ्यते, इत्थं स्यात् किमपि स्यात्। एवम् अस्माभिः चिन्तनं क्रियते। कपोलकल्पितं भवितुम् अर्हति। वयमेव स्वयम् एतत् चिन्तयामः, वास्तविकस्थितिः एव भिन्ना भविष्यति। अस्मिन् पर्याये अस्माकं भारतदेशे वयं स्थितिं पश्यामः। पूर्णतया नरेन्द्रमोदी महोदयस्य कृते समर्थनमेव न दत्तवन्तः। किमर्थम् इति पृष्टे सर्वत्र केचन प्रचारम् अपप्रचारं कृतवन्तः। एवं यदि करिष्यति तर्हि स संविधानमेव नाशयति इत्यादि प्रचारो जातः क्वचित्। एवं सूचनायाः अभावः। ये मतदानं कर्तुं गच्छन्ति ते स्पष्टतया एतत् न जानन्ति, अयं राष्ट्रस्य विकासं कर्तुं शक्नोति उत न शक्नोति। तस्य मन्त्रिणः ये भवन्ति ते समर्थाः भवन्ति, असमर्थाः भवन्ति। एतद्विषये जनाः न जानन्ति। यत् एवं ध्वनिवर्धकस्य समये पुरतः सभायाम् आगत्य यद्यद् उक्तवन्तः तत् सर्वं केचन श्रुतवन्तः, अतः अयं मास्तु इति केचन निर्णीतवन्तः। एवं स्थितिः अस्ति। अतः अस्माकं सूचनायाः अभावः अपि कदाचित् एतत् कारणं भवति। अमेरिकादेशस्यापि स्थितिं वयं पश्यामः। ट्रम्प् मास्तु इति परित्यक्तवन्तः, जो बैडन् भवतु इति स्वीकृतवन्तः, पश्चात् किं कृतवन्तः? अधुना ट्रम्प् एव भवतु इति पुनः स्वीकृतवन्तः। तेषां सूचनायाः अभावकारणेन ते परित्यक्तवन्तः। पुनः अधुना सूचना स्पष्टतया प्राप्ता, पुनः एषः एव देशस्य रक्षणं कर्तुम् अर्हति प्रभवति इति चिन्तितवन्तः। सूचनायाः अभावः अपि किं भवति? अस्माकं चिन्तनं प्रतिकूलत्वेन एतत् करोति। एवमेव अवधानस्य अनेकविधानि कारकाणि, आन्तरिकानि कारकाणि भवन्ति, बाह्यानि कारकाणि भवन्ति। एवम् अनेकविधानि
कारकाणि सन्ति। कथम् अस्माभिः एवं परिस्थितौ अवरोध परिस्थितौ अस्माभिः चिन्तनस्य विकासः कर्तव्यः। चिन्तनं कीदृशम् अस्माकं स्यात्, कथम् अस्माभिः चिन्तनं कर्तुं शक्यते इत्युक्तौ चिन्तनस्य अभ्यासः अस्माभिः कर्तव्यः। अभ्यासः प्रत्येकं जनं परिष्करोति। अभ्यासेन तु कौन्तेय वैराग्येण च गच्छ्यते इति श्रीकृष्णस्य उपदेशः अस्ति। अभ्यासेन यत् शक्यं तत् अन्यमार्गेण अस्माभिः साधयितुं न शक्यते। अतः अभ्यासः कर्तव्यः, चिन्तनस्य अभ्यासः कर्तव्यः। एकस्य विषयस्य अवगमः न जातः इत्यदि अस्माभिः तस्य विषयस्य अध्ययनं न स्थगनीयं, पुनः पुण्येन तद् विषये विचारः कर्तव्यः। गणितं कदाचित् कठिनं स्यात्, विज्ञानं कठिनं स्यात्, तस्य विषये पौनः पुण्येन अस्माभिः अध्ययनं क्रियते चेत् तस्य विश्लेषणात्मकं चिन्तनम् अस्माभिः कृत्वा अध्ययनं क्रियते, तदा अस्माकं कृते कठिनं न भवति। अतः चिन्तनस्य अभ्यासः अस्माभिः सर्वदा कर्तव्यः। एवमेव विचाराणां परिवर्तनं कर्तव्यम्। विचारः कदापि यथा कूपे जलं भवति तथा न स्यात्। विचारस्य परिवर्तनं सन्दर्भानुसारेण अस्माभिः कर्तव्यम्। यदि सुलोचनं सम्यक् नास्ति तर्हि सुलोचनमपि वयं परिवर्तयामः। तथा एव अस्माभिः चिन्तनमपि परिवर्तनीयम्। चिन्तनस्यापि परिवर्तनम् अस्माभिः कृत्वा चिन्तनस्य विकासः कर्तुं शक्यते। विचारस्य परिवर्तनम् अस्माभिः कर्तव्यम्। विचाराणां परिवर्तनं कथं शक्यते इति पृष्टे अस्माकं दृष्टिकोणस्य अस्माभिः यः विचारः चिन्त्यमानः अस्ति तत्र अनेके पक्षाः अस्माभिः चिन्तनीयाः। खण्डशः विभागं कृत्वा अस्माभिः चिन्तनं कर्तव्यम्। दृष्टिकोणस्य परिवर्तनेन अपि सुचिन्तनं शक्यते। अतः चिन्तनस्य विकासार्थं विविध दृष्टिकोणानाम् अपि आवश्यकता वर्तते। एवमेव ध्यानम् आवश्यकम्। ध्यानमेव साधनं वर्तते। अस्माकं ऋषयः मुनयः तपसः प्रभावादेव वेदादिकं सृष्टवन्तः, शास्त्राणि रचितवन्तः, स्मृत्यादि ग्रन्थान् आविष्कृतवन्तः। अतः ध्यानं तेषाम् अस्ति, तपः अस्ति तेषां। छात्राणामपि अध्ययनं तपः इत्युच्यते। अतः छात्रैरपि ध्यानं कर्तव्यम्। तदा कठिनोपि विषयः सरलः भविष्यति, अन्यथा सरलोपि विषयः कठिनः भविष्यति। एवं त्रुटीनां निरीक्षणं कर्तव्यम्। त्रुटयः कथं सञ्जायन्ते इत्यादिकमपि अस्माभिः चिन्तनीयम्। मानसिकस्थितेः परिवर्तनम्, असफलतायाः स्वीकारः, एवमेव पन्थाह्वानानि अस्माभिः स्वीकरणीयानि इत्यादिकम् एतत् सर्वम् आवश्यकं भवति। एवमेव चिन्तनस्य साधनं किम्? एवं विकासः कर्तव्यः तर्हि चिन्तनस्य साधनानि अपि सन्ति। उपसंहरामि। सम्प्रत्ययः आवश्यकः। चिन्तनार्थं सम्प्रत्ययः आवश्यकः। यः कोऽपि विषयः भवतु, अधिगमः इति एकः विषयः, दीपावलिः इति विषयः, तद्विषये अस्माभिः चिन्तनं कर्तुं शक्यते। अतः सम्प्रत्ययः आदौ अस्माकं कृते आवश्यकः भवति। विचारार्थम् इत्थं सम्प्रत्ययः अस्ति चेत् तदानीं चिन्तनं कर्तुं सम्प्रत्ययः साधनं भवति। द्वितीयम्, एकं चित्रं भवेत्। चित्रं कीदृशं? कुत्रचित् वयम् अटनार्थं गच्छामः अथवा अध्ययनार्थं गच्छामः, विश्वविद्यालयं प्रति गच्छामः, गुरोः अन्वेषणं कुर्मः। तत्र जालपुटं वयं पश्यामः। सामान्यतया अध्ययनवेलायां विश्वविद्यालयाः सन्ति। क्वचित् भवनविषये भवति, क्वचित् ग्रेड् विषये भवति। एवं भिन्नभिन्नं तत्र गुणवत्ताम् एवम् अस्ति इति दर्शयन्ति। अन्ततो गत्वा अस्माभिः तत्र गुणवत्ता विद्यालये, महाविद्यालये, विश्वविद्यालये वा गुणवत्ता का अस्ति, अध्यापकाः कीदृशाः सन्ति, कथं पाठयन्ति, तत्र शिक्षणोपकरणानि कीदृशानि सन्ति, इन्फ्रास्ट्रक्चर् विद्यालये
किं किम् अस्ति, मानवसंसाधनानि कानि सन्ति, एतत् सर्वं सचित्रं यत् दर्शितं भवति वेब्सैट् मध्ये, तादृशं विश्वविद्यालयम् अन्विष्य अध्ययनार्थम् अन्ततो गत्वा तत्र प्रविशामः। अतः चित्रं स्थापनीयं, केवलम् एवम् अवैलबिलिटी अस्ति इति स्थापनेन न शक्यते, एवं चित्रमपि कारणं भवति। एवमेव चिह्नमपि एकं साधनं भवति। यानचालकाः जानन्ति, सिग्नल् इति उच्यते, ट्राफिक् सिग्नल्स् इत्युच्यते। मार्गेपि चिह्नानि तत्र दृश्यन्ते, घट्टप्रदेशः अस्ति, सेतुप्रदेशः अस्ति, इत्थं रूपेण भवन्ति, अतः चिह्नरूपेण। एवं भाषा अपि चिन्तनस्य साधनत्वेन अस्माभिः स्वीकर्तुं शक्यन्ते। इत्थं चिन्तने अस्माभिः अवधेयाः अंशाः सन्ति। चिन्तनं मानवानां शक्तिः वर्तते। सर्वजीव साधारणः कश्चन धर्मः वर्तते चिन्तनं। चिन्तनम् उत्तमं भवति, उत्कृष्टं भवति। अस्माकं पोषकत्वेन चिन्तनम् अस्माभिः स्वीकर्तुं शक्यते। चिन्तनम् अवश्यं कर्तव्यम्। दुश्चिन्तनम् अस्माभिः कदापि न कर्तव्यम्। ओवर् थिङ्किङ्ग् न कर्तव्यम्। ओवर् थिङ्किङ्ग् इस् वेरि डेञ्जरस्। अतः सुचिन्तनम् अस्माभिः सर्वदा कृत्वा अस्माकं लोकयात्रां वयं निर्वहणं कर्तुं शक्नुमः इत्युक्त्वा अत्रैव उपसंहरामि। अवसरं दत्तवद्भ्यः वाक्यार्थ परिषत् संचालकेभ्यः, संयोजकेभ्यः एवं अन्येभ्यः सदस्येभ्यः अर्थज्ञं सन्दर्भे कथयामि। सर्वेभ्यः अपि यदि दोषाः सन्ति अवश्यं ते दोषाः क्षन्तव्याः।